क्षमा प्रार्थना अपराधसहस्राणि क्रियन्ते हरणिसंमया दासोऽयमेति मां मत्वा क्षमस्व परमेश्वरी। आवाहनं न जानामि न जानामि विसर्जनं पूजां चैव न जानामि क्षम्यतां परमेश्वरे। मन्त्रहीनं क्रियाहीनं भक्तिहीनं सुरेश्वरे यत्पूजितं मया देवी परिपूर्णं तदस्तु मे। अपराधशतं कृत्वा जगदम्बेति चोच्चरे यां गतिं समवाप्नोति नातां ब्रह्मादयः सुराः। सापराधोऽस्मि शरणं प्राप्तस्तां जगदम्बिके इदानीमनुकम्प्योऽहं यथेच्छसि तथा कुरु। अज्ञानात् स्मृते भ्रान्त्या यन्यूनामधिकं कृतं तत्सर्वं क्षम्यतां देवी प्रसीद परमेश्वरे। कामेश्वरी जगन्मातः सच्चिदानन्दविग्रहे गृहाणार्चामि मां प्रीत्या प्रसीद परमेश्वरे। गुह्याति गुह्य गोत्री त्वां गृहाणस्मत्कृतं जपां सिद्धिर्भवतु मे देवी तत्प्रसादात् सुरेश्वरे। श्रीजगदम्बा अर्पणमस्तु।